मनोगेहे मोहात् भवतिमिरपूर्णे मम मुहुः दरिद्राणि कुर्वन् दिनकरसहस्राणि किरणैः विधत्तां कामाक्षी प्रसृमरतमो वञ्चनचनः क्षणार्धं सान्निध्यं चरणमणिदीपो जननि ते। कवीनां चेतोवन् नखररुचि सम्पर्कि विबुध स्रवन्ति स्रोतावत् पटुमुखरितं हंसकरवैः दिनारम्भ श्रीवन् नियतमरुणच्छाय सुभगम् मदन्तः कामाक्ष्या स्फुरतु पदपङ्केरुहयुगम्। सदा किं सम्पर्कात् प्रकृतिकठिनैनाकिमकुटैः तटैर्निहाराद्रेः अधिकमनुना योगि मनसा विभिन्ते सम्मोहम् शिशिरयति भक्तानपि दृशाम् अदृश्यं कामाक्षी प्रकटयति ते पादयुगलम्। पवित्राभ्यामम्ब प्रकृतिमृदुलाभ्यां तव शिवे पदाभ्यां कामाक्षी प्रसभमभिभूतैः सचकितैः प्रवालैरम्भोजैः अपि च वनवासव्रतदशाः सदैवारभ्यन्ते परिचरितनानाद्विजगणैः। चिरादृश्याहंसैः कथमपि सदा हंससुलभम् निरस्यन्ति जाड्यम् नियतजडमद्यैकशरणम्। अदोषव्यासङ्गा सततमपि दोषाब्धिमलिनम् पयोजं कामाक्ष्याः परिहसति पादाब्जयुगली। सुरानामानन्द प्रबलनतया मण्डनतया नखेन्दुज्योत्स्नाभिः विसृमरतमः कण्डनतया पयोजश्रीद्वेष व्रतरततया त्वच्चरणयोः विलासः कामाक्षी प्रकटयति नैषाकरदशा। सितिं न कान्तीनां न करजनुषां पादनलिन छवीनां शोणिम्ना तव जननि कामाक्षि नमने। लभन्ते मन्दार ग्रथितनवबन्धूककुसुम स्रजां सामीचीन्यं सुरपुरपुरन्ध्री कचभराः। स्फुरन्मध्ये शुद्धे नखकिरणदुग्धाब्धिपयसां वहन्नब्जं चक्रं धरमपि च लेखात्मकतया श्रितो मात्स्यं रूपं श्रियमपि दधानो निरुपमां त्रिधामा कामाक्ष्याः पदनलिननामा विजयते। नखश्रीसन्नद्ध स्तपकनिचित स्वैश्च किरणैः पिशङ्गै कामाक्षी प्रकटितलसत्पल्लवरुचिः। सतां गम्यः शङ्खे सकलफलदाता सुरतरुः त्वदीयः पादोऽयं तुहिनगिरिराजन्यतनये। वषट्कुर्वन्माञ्जीरज कलकलैः कर्मलहरी हवींषि प्रोदण्डम् ज्वलति परमज्ञानदहने। महीयान् कामाक्षी स्फुटमहसि जोहोति सुधियां मनोवेद्यां मातः तव चरणयज्वा गिरिसुते। महामन्त्रं किञ्चिन् मणिकटकनादैर्मृदु जपन् क्षिपन् दिक्षु स्वच्छं न करुचिमयं भास्मनरजः। न तानां कामाक्षी प्रकृतिपटुरुच्चाट्य ममता पिशाचीं पादोऽयं प्रकटयति ते मान्त्रिकदशाम्। उदिते बोधेन्दौ तमसि नितरां जग्मुषि दशां दरिद्रां कामाक्षी प्रकटमनुरागं विदधती। सितेनाच्छाद्याङ्गं न करुचिपटेनाङ्घ्रियुगली पुरन्ध्री ते मातः स्वयमभिसरत्येव हृदयम्। दिनारम्भः सम्पन् नलिन विपिनानामभिनवः विकासो वासन्तः सुखविपिकलोकस्य नियतः। प्रदोषः कामाक्षी प्रकट परमज्ञानशशिनः चकास्ति त्वत्पाद स्मरणमहिमा शैलतनये। धृतच्छायं नित्यं सरसिरुहमैत्री परिचितम् निधानं दीप्तीनां निखिल जगतां बोधजनकम्। मुमुक्षूणां मार्ग प्रतनपटु कामाक्षि पदवी पदं ते पातङ्की परिकलयते पर्वतसुते। शनैस्तीर्त्वा मोहां बुधिमत समारोढु मनसः क्रमात् कैवल्याख्यां सुकृति सुलभां सौधवलभीं लभन्ते निःश्रेणीम् इव झटिति कामाक्षि चरणम्। पुरश्चर्याभिस्ते पुरमथन सीमन्तिनि जनाः। प्रचण्डार्तिक्षोभ प्रमथन कृते प्रातिभसरेत् प्रवाह प्रोदण्डी करणजलदाय प्रणमताम्। प्रदीपाय प्रौढे भवतमसि कामाक्षि चरण प्रसादौन्मुख्याय स्पृहयति जनोऽयं जननि ते। मरुद्भिः संसेव्या सततमपि चाञ्चल्यरहिता सदारुण्यं यान्ति परिणति दरिद्रान सुषमा। गुणोत्कर्षान्मञ्जीरज कलकलैस्तर्जनपटुः प्रवालं कामाक्ष्याः परिहसति पादाब्जयुगली। जगद्रक्षाधक्षा जलजरुचि शिक्षा पटुतरा सुरैर्नम्या रम्या सततमभिगम्या बुधजनैः। त्वयि लीलालोला श्रुतिषु सुरपालातिमुकुटी तटी सीमाधामा तव जननि कामाक्षि पदयोः। गिरां दूरौ चोरौ जडिमतिमिराणां कृत जगत् परित्राणौ शोनौ मुनिहृदयलीलैकनिपुणौ। नखैस्मेरौ सारौ। निगमवचसां खण्डितभव ग्रहोन्मादौ पादौ तव जननि कामाक्षि कलये। अविश्रान्तं पङ्कं यदपि कलयन् यावकमयम् निरस्यन् कामाक्षी प्रणमनजुषां पङ्कमखिलम् तुलाकोटिद्वन्द्वं दददपि च गच्छन्न तुलतां गिरां मार्गं पादो गिरिवरसुते लङ्कयति ते। प्रवालं सव्रीलं विपिन विवरे वेपयति या स्फुरल्लीलं बाला तपमधिकबालं दधति या रुचिं सान्ध्यां वन्ध्यां विरचयति या वर्धयतु सा शिवं मे कामाक्ष्याः पदनलिन पाटल्यलहरी। किरञ्ज्योत्स्नारीतिं नखमुखरुचा हंसमनसां वितन्वानः प्रीतिं विकचदरुणाम्भोरुहरुचिः प्रकाशश्रीपादः तव जननि कामाक्षि तनुते शरत्काल प्रौढिं शशिशकलचूड प्रियतमे। नखाङ्कुरस्मेर द्युति विमल गङ्गाम्बसि सुखम् कृतस्नानं ज्ञान अमृतममलम् आस्वाद्य नियतम् उदञ्चन्मञ्जीर स्फुरणमणिदीपे मम मनः मनोज्ञे कामाक्ष्याः चरणमणिहर्म्ये विहरताम्। भवाम्भोधौ नौकां जडिम विपिने पावकशिकाम् अमर्त्येन्द्रादीनाम् अधिमुकुटमुत्तं सकलिकाम् जगत्तापज्योत्स्नाम् अकृतकवचः पञ्जरपुटे शुकस्त्रीं कामाक्ष्याः मनसि कलये पादयुगलीम्। परात्मप्राकाश्य प्रतिफलन चुञ्चुः प्रणमताम् मनोज्ञः त्वत्पादः मणिमुकुरमुद्रां कलयते। यदीयां कामाक्षी प्रकृतिमसृना शोधकदशां विधातुं चेष्टन्ते वलरिपुवधूटी कचबराः।